वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशाला पक्षतः सर्वेषां सर्वासां च कृते स्वागतं सुस्वागतं च व्याहरामि। इदं त्रयोदशपत्रं पाठ्यग्रन्थः लघुशब्देन्दुशेखरः। लघुशब्देन्दुशेखरस्य कारकप्रकरणं आश्रित्य चर्चा प्रचलति। अद्य अन्यारादी तरर्तदिक शब्दांचूतर पदा याहि युक्ते इति सूत्रम आधृत्य व्याख्यानम प्रचलति। आदौ पाठस्य मुख्याः एवं भवन्ति। अन्त्य इति अर्थग्रहणम्, अन्यार्थक एक शब्द योगे कथम पंचमीति शंका, तस्याः समाधानम्, चैत्रात् पूर्वः फाल्गुनः इत्यत्र पंचमी न स्यात् इति शंका, शंकायाः समाधानम् च, पूर्वं कायस्य इत्यत्र पूर्वशब्द योगे कायस्य इत्यत्र कथम न पंचमी इति शंका, समाधानम् च, प्रभृत्यर्थ योगेपि पंचमी भवति। कार्तिक्याः प्रभृति ज्ञापकाश्रयणं न कर्तव्यम् इति मुख्यांशाः भवन्ति। आदौ उपक्रमः। इदं विधिसूत्रम्। अनेन सूत्रेण पंचमी विभक्तिर् विधीयते उपपद विभक्तियम्। अन्य आरात इतर रुते दिक्शब्दः अञ्चुतर पद आच आहि प्रभृति पदानाम योगे पंचमी विभक्ति भवति। क्रियान्वयाभावात् ध्रुवमपाये अपादानम् इति सूत्रेण अपादान संज्ञान सिद्ध्यति। अतः अपादाने पंचमी सूत्रस्य प्रवृत्तिर् न भवति। तथा च एतैः शब्दैः योगे पंचमी विधानाय पाणिनिना प्रयासः कृतः। अधुना सूत्रार्थः विविच्यते। अन्य आरात इतर रिते दिक्शब्द अञ्चूतर पद आच आहि इति पदच्छेदः भवति। दिशि दृष्टः शब्दः दिक्शब्द, अञ्चुः उतरपदं यस्य स अञ्चूतरपदः इति बहुव्रीहिसमासः। अन्यश्च अरात् च इतरश्च रिते च दिक्शब्दश्च अञ्चूतरपदश्च आच्च आहि च इति विग्रहे इतरेतर योग द्वंद्व समासे अन्यारादि तरर्त दिक् शब्दांचुतर पदा जाय तैः युक्तम्। अन्यारादि तरर्त दिक् शब्द अञ्चूतर पदा जाहि युक्तम्। तस्मिन् अन्यारादि तरर्त दिक् शब्दांचुतर पदा जाहि युक्ते इति। सप्तम्यन्तम् एकपदात्मकं सूत्रमिदं अपादाने पंचमीति सूत्रात् पंचमी पदम् अनुवर्तते। अन्य आरात इतर रिते दिक्शब्द अञ्चूतर पद शब्द आच प्रत्ययान्त आहि प्रत्ययान्तानां शब्दानां योगे पंचमी भवति इति सूत्रार्थः प्रतिपादितः दीक्षितेन। सूत्रे अन्त्य पदग्रहणम् अन्त्यार्थम् इति दीक्षितेन प्रतिपादितम्। अन्त्ये इति अर्थग्रहणम् इति तेन उक्तम्। तद्विषये विचारः क्रियते। सूत्रे अन्य पदेन न केवलं शब्दस्वरूपस्य ग्रहणं भवति किन्तु तदर्थस्य ग्रहणं भवति। तेन अन्य पर्यायवाचक शब्द योगेपि पंचमी भवति।
अन्यः भिन्नः इतरः इति पर्यायवाचकाः शब्दाः भवन्ति। अतः घटाद् भिन्नः इत्यादौ अनेन सूत्रेण पञ्चमी विहिता। अत्र अन्य शब्दः न वर्तते, किन्तु अन्य शब्दार्थकः भिन्न शब्दः, भिन्न शब्दस्य योगे अपि पञ्चमी भवति इति अस्य कथनस्य तात्पर्यम्। अन्य पदेन पर्यायवाचक शब्दानां ग्रहणे इतरस्यापि ग्रहणं भवेत्। अतः पुनः अत्र सूत्रे इतर ग्रहणं व्यर्थं भवति। अतएव सिद्धान्तकौमुद्याम् इतर ग्रहणं प्रपञ्चार्थम् इति दीक्षितेन उक्तम्। प्रपञ्चार्थम् एव इतर ग्रहणं, इतर ग्रहण अभावेपि अन्य ग्रहणेन इतर पदस्य ग्रहणं स्यात् इति दीक्षितस्य आशयः। अन्य शब्दस्य अर्थः भेदवान् इति नागेशः वदति। अन्य शब्दस्य भेदविशिष्टार्थकत्वं स्वीकृतं। भेदवान् पदे भागद्वयं वर्तते, भेद इति प्रकृतिभागः, वान् इति प्रत्ययभागः। अतः पटात् अन्यः घटः इत्यत्र पटात् तदनन्तरं भेद तदनन्तरं वान् घट तदनन्तरं घट इति। अत्र पटस्य भेदे स्वप्रतियोगिताकत्वसम्बन्धेन अन्वयो विधीयते। मत्तु प्रत्ययस्य वान् इति मया उक्तं, नाम तत्र मतु प्रत्ययः, मतु प्रत्ययस्य स्वरूपसम्बन्धेन घटे अन्वयः। भेदस्य घटे अन्वयात् घटः भेदस्य अनुयोगी भवति। अतएव स्वानुयोगिकत्वसम्बन्धेन घटस्य भेदे अन्वयो भवति। तथा च पटात् अन्यो घटः इति वाक्यस्य पटप्रतियोगिकः योः भेदः तादृशभेदानुयोगिकः पटः इति अर्थः भवति। अत्र विषये नागेशमतम् उपस्थाप्यते। अन्यशब्दस्य भेदविशिष्टो अर्थो न भवति, अपि तु भेदः अर्थः। भेदशब्दे भिद् धातुः वर्तते, भेदनक्रिया अस्ति। कोऽपि अवधिः अवश्यं भवेत्, क्रियां प्रति अवधेः ध्रुवत्वम् अस्माभिः स्वीकृतम्। अतः भिन्नशब्दस्य योगे ध्रुवमपाये अपादानम् इति सूत्रेण अपादानसंज्ञायां पञ्चमीविधानं सम्भवति। अतः अन्यरात् इति सूत्रे अन्यशब्दस्य अन्यार्थकत्वस्वीकारे न किमपि प्रयोजनम् इति शङ्का आयाति। वस्तुतः अन्यः क्रिया न भवति, अतः अन्यशब्दयोगे ध्रुवमपाये अपादानम् इति सूत्रेण अपादानसंज्ञा न सम्भवति। इत्थम् अन्यरादितरेर्तदिक् इति सूत्रेण अन्यशब्दस्य योगे पञ्चमीविधानं करणीयम्। एवं च सूत्रे इतरग्रहणं चरितार्थम्। अतः भाष्ये अर्थग्रहणं न कृतम्, अतः इतरग्रहणं न प्रपञ्चार्थम् इति नागेशस्य मतम्। दीक्षितेन उक्तम् इतरग्रहणं प्रपञ्चार्थम्, किन्तु नागेशेन एतद् प्रत्याख्यातम्। ध्रुवमपाये अपादानम् इति सूत्रेण अपायशब्देन भेदस्य ग्रहणं भवति। पञ्चमीविभक्तेः इतरत्रापि विभागः विभक्तम् इति उक्त
उक्त्वा विभागार्थकस्य विभक्ति शब्दस्य भेदार्थः अंगीकृतः। भिदिर विदारणे इति धातोः घञ् प्रत्यये भेद शब्दः निष्पन्नः। भेदज्ञानस्य विषयो भवति विदारणम्। विश्लेषजनक क्रियायाः अर्थे भेद शब्दस्य प्रयोग भवति। अतः भेद शब्द योगे ध्रुवमपाय अपादानम् इति सूत्रेण अपादान संज्ञायाः विधानं संभवति। भेद शब्दस्य क्रियार्थकत्वात् अपादान संज्ञा भवति। एवं च घटात् भेदः इत्यत्र पञ्चमी सिध्यति। किञ्च अन्य शब्दस्य अन्यार्थक स्वीकारे अपि घटाद् भिन्नः इत्यत्र पञ्चमी विभक्तिः नैव संभवति। यतः अन्य शब्दस्य अर्थो भवति भेदवान्। भेदवान् इत्यस्य संबंधितया विवक्षायां घटियो भेदः इति प्रयोगः स्यात्। अन्य शब्दो न क्रियार्थकः। अतः अन्य शब्दस्य योगे अप्राप्तायाः पञ्चम्याः पञ्चमी विधानाय अन्यरात् इति सूत्रं प्रणीतं पाणिनिना। अन्यार्थक शब्दस्य ग्रहणाभावात् एव घटो न पटः इत्यत्र पञ्चमी नैव भवति। अन्यथा घटाद् भिन्नः पटः इत्यत्र यथा अन्यार्थक भिन्न शब्दस्य योगे पञ्चमी भवति, तथैव नयः भिन्नार्थत्वात् घटो न पटः इत्यत्रापि अनेन सूत्रेण पञ्चमी भविष्यति। अन्यार्थक एक शब्द योगे कथं पञ्चमी इति शंका उत्थाप्यते। यदि सूत्रे अन्य शब्दस्य योगे पञ्चमी भवति, अन्यार्थक शब्द योगे पञ्चमी न भवति इति उच्येत, तर्हि घटात् एकः इत्यत्र कथं पञ्चमी विभक्तिः स्यात् इति शंका उदेति। यतो हि एक शब्दः अन्यार्थकः, यथा उच्यते एको अन्यार्थे प्रधाने च समाने कबली तथा साधारणे समाने अल्पे संख्यायां च प्रयुज्यते। अत्र समाधानं क्रियते। वस्तुतः घटादेकः इति प्रयोगः असाधुः एव। अतः भाष्यकारेण अन्य शब्दस्य अन्यार्थकत्वं नैव स्वीकृतम्। अतएव सूत्रे इतरग्रहणं चरितार्थम् इति नागेशमतम्। आरात् शब्दस्य उदाहरणं प्रस्तूयते। आरात् बनात् इति उदाहरणम्। अत्र आरात् शब्दयोगे बनशब्दात् पञ्चमी विभक्तिः विधीयते। आरात् दूरसमीपयोः इति कोशवचनात् आरात् शब्दस्य अर्थद्वयम् अस्ति। दूरसमीप उभयार्थकः आरात् शब्दः एतत् शब्दयोगे पञ्चमी विभक्ति भवति। अत्र दुरान्तिकार्थिकेभ्यो द्वितीया इति सूत्रेण प्राप्तायाः द्वितीयायाः अनेन बाधो भवति। ऋते शब्दस्य उदाहरणं भवति ऋते कृष्णात् इति। अत्र वर्जन इत्यर्थः कृष्ण साक्षात्कारं विना न सुखम् इति वाक्यस्य तात्पर्यम्। अत्र ऋते शब्दस्य योगे कृष्णशब्दात् पञ्चमी विभक्तिः विधीयते। दिक्शब्दस्य उदाहरणं भवति पूर्वो ग्रामात्
इति अत्र दिक् शब्द इत्यस्य अर्थः भवति दिशि दृष्टः दिक् शब्दः अत्र दिग्वाचक पूर्व शब्दस्य योगे ग्रामात् इत्यत्र पंचमी विभक्तिः विधीयते सूत्रे शब्द ग्रहण सामर्थ्यात् रुढ़्या दिशायां दृष्टस्य एव दिक् शब्दस्य ग्रहणं भवति किन्तु यौगिकस्य इन्द्रादि शब्दस्य ग्रहणं न भवति अतएव पूर्वो ग्रामात् इति उदाहरणं प्रस्तुतं दीक्षितेन चैत्रात् पूर्वः फाल्गुनः इत्यत्र पंचमी न स्यात् इति शंका आगच्छति चैत्रात् पूर्वः फाल्गुनः इत्यत्र पूर्व शब्दः कालवाचकः प्राकृतसूत्रेण दिग्वाचक शब्दस्य योगे एव पंचमी विधीयते अतः चैत्रात् इत्यत्र कालवाचक पूर्व शब्दस्य योगे पंचमी न स्यात् इति शंका उत्थापिता अधुना समाधानं क्रियते अत्र सूत्रे दिक्पदं नोपदिष्टं तर्हि किम् उपदिष्टं दिक् शब्दः इति आनुपूर्व्यः उपदेशः कृतः पाणिनिना अर्थात् दिशि दृष्टः शब्दः इति विग्रहे दिक् शब्दः निष्पन्नः अतएव दिगर्थे दृष्टानां शब्दानां योगे पंचमी विधीयते चैत्रात् पूर्वः फाल्गुनः इत्यत्र यद्यपि पूर्व शब्दः कालवाचकः तथापि दिगर्थे पूर्व शब्दस्य दृष्टपूर्वत्वात् पूर्व शब्दस्य योगे चैत्रात् इति पंचमी सिद्ध्यति अतएव सिद्धान्तकौमुद्यां संप्रति देशकालवृत्तिना योगेपि भवति इति उक्तम् पूर्वं कायस्य इत्यत्र पूर्व शब्द योगे कायस्य इत्यत्र कथं न पंचमी इति प्रश्नः आगच्छति पूर्वं कायस्य इत्यत्र पूर्व शब्दो वर्तते सतु दिशि दृष्टः अतः अन्यारादि तरेतदिक शब्दान्तु चरपदादाहि युक्ते इति सूत्रेण दिग्वाचक पूर्व शब्दस्य योगे काय इत्यत्र पंचमी स्यात् तर्हि कथं संष्ट्यन्तः प्रयोगः कृतः इति शंका उदेति नेक्स्ट अधुना समाधानम् उपस्थाप्यते पूर्वं कायस्य इत्यत्र कायस्य पूर्वः भागः काय अवयव अवयववाचक पूर्व शब्द योगे अनेन सूत्रेण पंचमी न भवति एवं च अवयववाचक पराद्दि शब्द योगेपि पंचमी न भवति किं प्रमाणं तस्य परमामृडितम् इति पाणिनि सूत्रम् एव प्रमाणं तस्य परमामृडितम् इति सूत्र निर्देशात् एतत् ज्ञायते तस्य परमामृडितम् इति सूत्रेण द्विरुक्तघटकस्य उत्तरावयवस्य आमृडितसंज्ञा विधीयते अत्रापि अवयववाचकपरशब्दस्य योगे अवयवीवाचकात् तत्शब्दात् पंचमी विधाने तस्मात् परमामृडितम् इति सूत्रं स्यात् परन्तु पंचमी निर्देशः नैव कृतः एवं च षष्ट्यन्त प्रयोगो विहितः अनेन ज्ञायते यत् अवयववाचि योगे पंचमी न भवति ज्ञापकं सर्वदा सजातीय अपेक्षं भवति अतः अस्मात् अयं पूर्वो भागः कायस्य इति वाक्ये
अवयववाचक पूर्वशब्दस्य योगे अवयववाचकात् इदं शब्दात् पञ्चमे विभक्तेः बाधो न भवति। अत्र तु उत्पत्तिकालं नीत्वा अवयवे पूर्वत्वस्य परत्वस्य च व्यवहारः एव कृतः। अञ्चूतरपदस्य उदाहरणम् उपस्थाप्यते अधुना। प्राक् प्रत्यग्वाग्रामात् अञ्चूतरपदस्य अर्थो भवति यस्य उत्तरपदे अञ्चुधातुः वर्तते, यथा प्राक् प्रत्यक्शब्दः। अत्र प्राक् प्रत्यक्शब्दस्य च योगे ग्रामशब्दात् पञ्चमी साधिता। सूत्रे अञ्चूतरपदग्रहणं व्यर्थम् इति शङ्का गच्छति। प्राक् प्रत्यक्पदद्वयं दिग्वाचकम्, अतः प्राक्ग्रामात् प्रत्यग्रामात् इत्यत्र दिक्शब्दयोगे पञ्चमी विधानं संभवति। अतः पुनः सूत्रे अञ्चूतरपदग्रहणं नावश्यकम् इति शङ्का। अधुना समाधानं क्रियते। प्राक् प्रत्यक् च दिग्वाचकौ स्तः, अतः दिग्योगे पञ्चमी विधानं संभवति। परन्तु षष्ठ्यतसर्थप्रत्ययेन इति सूत्रेण पञ्चमीं बाधित्वा षष्ठी प्राप्नोति। यतो हि प्राक् प्रत्यक् इत्यत्र अस्ताति प्रत्यये अञ्चेः लुक् इति सूत्रेण अस्ताति प्रत्ययस्य लुकि प्राक् प्रत्यक् इति पदद्वयं निष्पन्नम्। एवं च अस्ताति प्रत्ययान्तः प्राक् प्रत्यक् च दक्षिणोत्तरभ्याम् अत सुच् इत्यस्य यः अर्थः दिग्देशे कालरूपः, सो अर्थः यस्य प्रत्ययस्य सः अतसर्थप्रत्ययः। अस्ताति प्रत्ययात् आरभ्य आहि प्रत्ययान्तं यावत् तदन्तस्य योगे षष्ठी भवति। अतः प्राक् प्रत्यक् ग्रामात् इत्यत्र षष्ठी अतसर्थप्रत्ययेन इति सूत्रेण प्राप्तां षष्ठीं बाधनाय सूत्रे अञ्चूतरपदग्रहणम् आवश्यकम् इति दीक्षितेन समाहितम्। आच् प्रत्ययान्तस्य उदाहरणं विविच्यते अधुना। उदाहरणं भवति दक्षिणाग्रामात् इति। दक्षिणस्यां दिशित्यर्थे दक्षिणाताच् इति आच् प्रत्ययः, अतः आच् प्रत्ययान्तस्य दक्षिणाशब्दस्य योगे ग्रामशब्दात् पञ्चमी विधीयते। आहि प्रत्ययान्तस्य उदाहरणं भवति दक्षिणाहि ग्रामात् इति। अत्र दक्षिणाशब्दात् आहि च दूरे इति सूत्रेण आहि प्रत्यये दक्षिणाहि शब्दः निष्पन्नः। अतः आहि प्रत्ययान्तस्य दक्षिणाहि शब्दस्य योगे ग्रामात् इत्यत्र पञ्चमी विधीयते। षष्ठी अतसर्थ इति सूत्रस्य अपवादभूतम् इदं सूत्रम्। भवात् प्रभृति आरभ्य वा सेव्यो हरि इत्यत्र कथं पञ्चमी इति शङ्का आगच्छति। प्रभृति शब्दयोगे पञ्चमी विभक्ति विधानाय किमपि सूत्रं पाणिनिना नोपदिष्टम्। अतः प्रभृति शब्दस्य योगे भवात् इत्यत्र कन्तं पञ्चमी इति शङ्का आगच्छति। अत्र समाधानं क्रियते। कार्तिक्याः प्रभृति इति प्रयोगविहितः भाष्यकृतः। अत्र प्रभृति शब्दयोगे पञ्चमी साधिता भाष्ये। अतः भाष्यप्रयोगात्
प्रभृति पदयोगेपि पंचमी भवति इति ज्ञाप्यते। प्रभृत्यर्थ योगेपि पंचमी, नागेशस्य मते प्रवृत्यर्थ योगेपि पंचमी भवति, न केवलम प्रवृत्ति शब्दस्य योगे अपितु तदर्थक शब्दस्य योगे अपि पंचमी भवति। अपादाने पंचमी इति सूत्रे यतश्च अध्वकाल निर्माणं ततः पंचमी इति वार्तिकस्य प्रत्याख्यानावसरे प्रवृत्ति शब्दस्य अभावेपि तदर्थ सत्तमत्रेण इत्यर्थेकेन प्रवृत्त्यर्थ योगे पंचमीति वचनेन प्रवृत्त्यर्थ योगेपि पंचमी स्यात् इति ध्वन्यते। यथा आवीचीमारभ्य मेरुपृष्ठपर्यन्तं भूलोके, मेरुपृष्ठात् आरभ्य ध्रुवपर्यन्तं ग्रह नक्षत्र तारागण चित्रित अंतरिक्षलोक इति भाष्य प्रयोगे आरभ्य शब्दस्य योगे मेरुपृष्ठात् इत्यत्र पंचमी विहितः। अत्र आरभ्य शब्दः प्रवृत्त्यर्थकः भवति, अतैव आरभ्य शब्दस्य योगे अपि पंचमी भवति। आवीचीमारभ्य इत्यत्र कथं पंचमी न विहिता इति पुनरपि शंका गच्छति। यदि आरभ्य शब्दस्य योगे मेरुपृष्ठात् इत्यत्र पंचमी विहिता, तथैव आवीचीम् आरभ्य पंचमी कथं न कृता इति शंका। नेक्स्ट, अधुना समाधानम् उपस्थाप्यते। आरभ्य पदस्य अवधिः इत्यर्थः, अवधौ पंचम्यंत पदार्थस्य अभेद संबंधेन अन्वय भवति। यद्यपि आरभ्य पदस्य अवध्यर्थः, किंतु विभाग अभावात् ध्रुवमपाये अपादानम् इति सूत्रेण पंचमी न भवति। यद्यपि मेरुपृष्ठस्य अवधौ विशेषण विधया अन्वयो भवति, तथापि प्रवृत्त्यर्थ योगे पंचमी इति भाष्यवचनात् मेरुपृष्ठ शब्दात् पंचमी विहिता। आवीचीमारभ्य इत्यत्र गृहीत्वा पदम अध्याहृत्य आवीचीम गृहीत्वा आरभ्य इति गृहीत्वा योगे आवीची शब्दे द्वितीया विधेया इति समाहितम्। कार्तिक्याः प्रभृति ज्ञापकाश्रयणम् न कर्तव्यम् इत्यस्मिन् विषये चर्चा क्रियते। वस्तुतः पूर्वोक्त ज्ञापकस्य उपयोगो नास्ति, ज्ञापक वचनं विना पिष्टसिद्धिर्भवति, अवधित्वं तस्य समविव्याहृत पदार्थ निरूपितं गम्यमान क्रियापेक्ष्यम् इति अपादानत्वात् एव अत्र पंचमी सिद्धा। कार्तिकतो विभक्तेः, अतएव कार्तिक्य अवयवाधिक्ये आग्रहायणी घटिते मासे कार्तिके मादाय गते आग्रहायणी इति बोधः। भवात् प्रभृति आरभ्य वा इत्यत्र भवकालात् विभक्तेः, अतः अत्र मरणान्ते काले भवकालमादाय हरिः सेव्यः इति बोधः। बहिर्योगे पंचमी भवति, उदाहरणं यथा ग्रामात् बहिः, बहिःशब्दयोगे पंचमी विधानाय किमपि सूत्रं वार्तिकं वा न वर्तते, अतः ग्रामात् बहिः इत्यत्र बहिःशब्दयोगे कथं पंचमी भवति इति प्रश्नः समुदेति। अपपरि बहिरञ्चभ्यः पंचम्या इति सूत्रेण पंचम्यन्तेन सुवन्तेन सुवन्तः बहिःशब्दस्य समासो विधीयते। यदि बहिःशब्दयोगे पंचमी न भवति तर्हि पंचम्यन्तेन साकं समासविधानम् असम्भवं स्यात्, अतः समासविधानं व्यर्थीभूय बहिःशब्दयोगे पंचमी भवति इति
ज्ञापयति। अत्र नागेशमतं विवेच्यते। अपपरिवर्जनार्थौ कर्म प्रवचनयु एव। कर्म प्रवचनीय योगे पंचमी अपांग परिवेति सूत्रेण पंचमी भवति। अतः लक्षण प्रतिपदोक्त परिभाषया अपपरिनिमित्तस्य ग्रहणं भवति। तथा च वैशब्दस्य पञ्चम्यन्तेन समासः सिद्ध, षष्ट्यन्तेन साकं समासस्य प्राप्तिरेव नास्ति। अतः षष्ट्यन्तेन साकं समासवारणाय वैशब्दस्य पञ्चम्यन्तेन साकं समास भवति इति ज्ञापनं नावश्यकम्। एवं च अपपरि अञ्चुतरपदानां पञ्चम्यन्तेन सह समासो भवति, न तु षष्ट्यन्तेन इति ज्ञापक स्वीकारोऽपि व्यर्थः। लक्षण प्रतिपदोक्त परिभाषया षष्ट्यन्तस्य समासनिवृत्तिः सिद्धा एव। सूत्रे वैशब्दस्य उपादानं कथं न कृतम् इति शङ्का उदेति। ज्ञापनं स्वीकृत्य वैशब्दयोगे पञ्चमी विधानं न करणीयम्। अन्यारार्थ इति सूत्रे एव वैशब्दस्य उपदेशः कर्तव्यः, वैशब्दस्य सन्निवेशः करणीयः सूत्रे, तेन पञ्चमी सिद्ध्यति। अतः ज्ञापक स्वीकारः न समीचीनः इति शङ्का आगच्छति। अत्र समाधानं क्रियते। वस्तुतः सूत्रे वैशब्दस्य उपदेशे कृते करस्य करवो वही इति वाक्यस्य उपपत्तिः न स्यात्, वैशब्दस्य योगे पञ्चमी स्यात्। परन्तु ज्ञापकम् आश्रित्य पञ्चमी विधाने ज्ञापक सिद्धं न सर्वत्र इति परिभाषया करस्य करवो वही इत्यत्र पञ्चमी वारणं संभवति। एवं च वैशब्दयोगे करस्य इत्यत्र षष्ठी विभक्तेः उपपत्तिः स्यात् एव। इत्थं सूत्रं व्याख्यातम्। अधुना पाठ्यस्य सारांशः उपस्थाप्यते। अन्यारातिति विधिसूत्रम्। अनेन सूत्रेण पञ्चमी विभक्ति भवति। अन्य आरातितर रिते दिक्शब्दः अञ्च्युतरपद आच् प्रत्ययान्त आहि प्रत्ययान्त शब्दाया शब्दानां योगे पञ्चमी भवति। सूत्रे अन्य शब्द उपादानेन अन्यार्थस्य ग्रहणं भवति, अर्थात् अन्य भिन्न इतरादीनां योगे पञ्चमी भवति। अन्यार्थस्य ग्रहणे इतर पदस्य अन्तर्भावात् सूत्रे पुनः इतर ग्रहणं प्रपञ्चार्थम् इति लिखितेन उक्तम्। नागेशमने मते अन्य शब्देन अन्यार्थग्रहणं न कर्तव्यम्। नागेशमते अन्य शब्दस्य न भेदविशिष्टः अर्थः अपि तु भेदः एव अर्थः। घटाद् भिन्नः इत्यत्र अनेन सूत्रेण पञ्चमीति लिखितस्य मतम्। घटाद् भिन्नः इत्यत्र ध्रुवमपाय अपादानम् इति सूत्रेण अपादानसंज्ञा विधीयते। एवं च अपादाने पञ्चमी इति पञ्चमी। घटात् एकः इति प्रयोगः असाधु एव। दिशि दृष्टः शब्दः दिक्शब्दः। अवयववाचकपूर्वशब्दस्य योगे पञ्चमी न भवति। षष्ठी अतसर्थ प्रत्ययेन इति सूत्रेण प्राप्तां षष्ठीं वारणाय सूत्रे अञ्च्युतरपदग्रहणं कृतम्। प्रभृतिशब्दयोगेऽपि पञ्चमी भवति। दीक्षितमते प्रभृत्यर्थशब्दयोगेऽपि पञ्चमी, वैशब्दयोगेऽपि पञ्चमी भवति इति शब्दः।